श्री श्रीत्रिपुरसुन्दरि अष्टकम् कदम्बवनचारिणीं मुनिकदम्बकादम्बिनीं नितम्बजितभूधरां सुरनितम्बिनी सेवितां नवाम्बुरुहलोचनामभिनवाम्बुदश्यामलां त्रिलोचनकुटुम्बिनीं त्रिपुरसुन्दरीमाश्रये कदम्बवनवासिनीं कनकवल्लकीधारिणीं महाहमणिहारिणीं मुखसमुल्लसद्वारुणीं दयाविभवकारिणीं विशदरोचनाचारिणीं त्रिलोचनकुटुम्बिनीं त्रिपुरसुन्दरीमाश्रये कदम्बवनशालया कुचभरोल्लसन्मालया कुचोपमितशैलया गुरुकृपालसद्वेलया मदारुणकपोलया मधुरगीतवाचालया कयापि घननीलया कवचिता वयं लीलया कदम्बवनमध्यगां कनकमण्डलोपस्थिताम् षडम्बुरहवासिनीं सततसिद्धसौदामिनीं विडम्बितजपारुचिं विकचन्द्रचूडामणिं त्रिलोचनकुटुम्बिनीं त्रिपुरसुन्दरीमाश्रये कुचाञ्चितविपञ्चिकां कुटिलकुन्तललाङ्कृताम् कुशेशयनिवासिनीं कुटिलचित्तविद्वेषिणीम् मदारुणविलोचनां मनसि जारिसम्मोहिनीम् मतङ्गमुनिकन्यकाम् मधुरभाषिणीमाश्रये स्मरेत् प्रथमपुष्पिणीं रुधिरभिन्दुनीलाम्बराम् गृहीतमधुपात्रिकां मधविगोर्णनेत्राञ्चलाम् घनस्थनभरोन्नताम् गलितचूलिकां श्यामलाम् त्रिलोचनकुटुम्बिणीं त्रिपुरसुन्दरीमाश्रये सकुङ्कुमविलेपनामलकचुम्बिकस्तूरिकां समन्दहसितेक्षणां सशरचापपाशाङ्कुशाम् अशेषजनमोहिनी मरुणमाल्यभूषाम्बरां जपाकुसुमभासुराम। जपविधौ स्मराम्यम्बिकाम् पुरन्धरपुरन्ध्री काचिकुरभन्धसैरन्ध्रिकाम् पितामहपतिव्रता पटुपटीरचर्चारताम् मुकुन्दरमीमणीलसदलङ्क्रियाकारिणी भजामि भुवनाम्बिकाम्, सुरवधूटिका इति परमहंस परिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतत्रिपुरसुन्दरी अष्टकम्